एकः शृगालः एकः शृगालः वनं गच्छति एकः शृगालः वनं गच्छति पिपासा तस्य बुभुक्षा पिपासया बुभुक्षया वनं गच्छति सः वनं गच्छति किमपि न लभते तत्र गच्छति किमपि न लभते इतोऽपि गच्छति किमपि न लभते इतोऽपि गच्छति किमपि न लभते श्रान्तः जायते खिन्नः जायते सः श्रान्तः जायते खिन्नः जायते किं च करोति सः किं च करोति किं च करोति सः किं च करोति वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति स्वेदः जायते तृषा जायते तस्य स्वेदः जायते तृषा जायते किं च पश्यति सः किं च पश्यति किं च पश्यति सः किं च पश्यति पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् उपरि उपरि लतासु दृश्यते च तत्फलम् उपरि उपरि लतासु दृश्यते च तत्फलम् अनुक्षणं तन्मुखे रसः जायते अनुक्षणं तन्मुखे रसः जायते किं च करोति सः किं च करोति किं च करोति सः किं च करोति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति स्वेदः जायते श्रमः जायते तस्य स्वेदः जायते श्रमः जायते किं कथयति सः किं कथयति किं कथयति सः किं कथयति आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् इत्येवं कथयति सः पलायते इत्येवं कथयति सः पलायते इत्येवं कथयति सः पलायते નમો નમઃ. કેમ છો મિત્રો? સૌ મજામાં ને? તો આપણે સંસ્કૃત ભાષાને સરળ રીતે શીખવા અને બોલવા માટે આપણે ઘણા બધા બિંદુઓનો પરિચય મેળવ્યો. તો હવે આપણે સંસ્કૃતને વધારે સરળ બનાવવા માટે એક નવા બિંદુ તરફ આગળ વધીએ. તો ચાલો મિત્રો, આગળ વધવું છે ને? તો ચાલો આગળ વધીએ. નમો નમઃ. ગૃહસ્ય પૂરતઃ કઃ અસ્તિ? ગૃહસ્ય પૂરતઃ કઃ અસ્તિ? વદતુ છાત્રાः. चिन्तयतु. शोभनं गृहस्य पुरतः युवकः अस्ति.
युवकस्य पृष्ठतः किम् अस्ति? युवकस्य पृष्ठतः किम् अस्ति? शोभनं गृहयुवकस्य पृष्ठतः गृहमस्ति। युवकस्य पृष्ठतः गृहम् अस्ति। वृक्षस्य वामतः का अस्ति? वृक्षस्य वामतः का अस्ति? चिन्तयतु छात्राः। शोभनं वृक्षस्य वामतः बालिका अस्ति। वृक्षस्य दक्षिणतः कः अस्ति? वृक्षस्य दक्षिणतः कः अस्ति? वदतु छात्राः। शोभनं वृक्षस्य दक्षिणतः बालकः अस्ति। वृक्षस्य उपरि कः अस्ति? वृक्षस्य उपरि कः अस्ति? शोभनं वृक्षस्य उपरि वानरः अस्ति। वृक्षस्य अधः कः अस्ति? वृक्षस्य अधः कः अस्ति? उत्तमं वृक्षस्य अधः पुरुषः अस्ति। धन्यवादः। तो विद्यार्थी मित्रों, આપણે જોયું કે કઈ રીતે સરળતાથી આપણે પ્રશ્નોના જવાબ મેળવી શકીએ છીએ। વિદ્યાર્થી મિત્રો, આપણે સંસ્કૃત શીખવા માટે ઘણા બધા સરળ એકમોના ઉપયોગથી આપણે વ્યવહારિક સંસ્કૃત શીખીએ છીએ। તો હવે આપણે એક એવા જ સરળ એકમ તરફ આગળ વધીએ। તો ચાલો વિદ્યાર્થી મિત્રો આગળ વધીએ। સહ ઇતઃ તતઃ ગચ્છતિ। સહ ઇતઃ તતઃ ગચ્છતિ। સહ कुतः आगच्छति? सः कुतः आगच्छति? चिन्तयतु छात्राः। शोभनं सः ततः आगच्छति। कुतः जलम् आनयतु? कुतः जलम् आनयतु? चिन्तयतु छात्राः। उत्तमं ततः जलम् आनयतु। बालकः कुतः गृहं गच्छति? बालकः कुतः गृहं गच्छति? विचारयन्तु। उत्तमं बालकः इतः गृहं गच्छति। बालिका कुतः आपणं गच्छति? बालिका कुतः आपणं गच्छति? शोभनं बालिका इतः आपणं गच्छति। कृषकः कुतः गृहं गच्छति? कृषकः कुतः गृहं गच्छति? वदतु छात्राः। शोभनं कृषकः इतः गृहं गच्छति। सः कुतः गृहं गच्छति? सः कुतः गृहं गच्छति? उत्तमं सः विद्यालयतः गृहं गच्छति। रमेशः कुतः आगच्छति? रमेशः कुतः आगच्छति? वदतु छात्राः। चिन्तयतु। शोभनं रमेशः हिमालयतः आगच्छति। सः कुतः धावति? सः कुतः धावति? उत्तमं
સહ ઇતઃ ધાવતી કુતઃ દીપમ આનયતિ કુતઃ દીપમ આનયતિ શોભનમ તતઃ દીપમ આનયતિ. તો વિદ્યાર્થી મિત્રો, આપણે જોયું કે સરળતાથી કઈ વસ્તુ કે વ્યક્તિ ક્યાંથી આવે છે અને ક્યાં જાય છે એમનો પરિચય આપણે મેળવ્યો. મિત્રો, સંસ્કૃત સંભાષણની આ શ્રેણીની અંદર આપણે ઘણા બધા સરળ એકમોને સમજ્યા. હજી પણ આપણે એક સરસ મજાના એવા જ એક સરળ એકમ તરફ આગળ વધવું છે. અને આગળ વધતા આપણે એ શીખવાનું છે કે સરળ રીતે સંસ્કૃત બોલવા માટે કેવા કેવા શબ્દોની જરૂર પડે છે. તો ચાલો આપણે સમજીએ. શશકઃ શીઘ્રમ ધાવતી. શશકઃ શીઘ્રમ ધાવતી. કચ્છપઃ મંદમ ચલતી. કચ્છપઃ મંદમ ચલતી. અશ્વઃ શીઘ્રમ ધાવતી. અશ્વઃ શીઘ્રમ ધાવતી. ગજઃ મંદમ ચલતી. ગજઃ મંદમ ચલતી. લોકયાનમ શીઘ્રમ ચલતી. લોકયાનમ શીઘ્રમ ચલતી. शकटम मंदम चलती. शकटम मंदम चलती. श्वानः शीघ्रं धावति. श्वानः शीघ्रं धावति. अजा मंदम चलती. अजा मंदम चलती. सिंहः उच्चैः गर्जति. सिंहः उच्चैः गर्जति. बिडालः नीचैः वदति. बिडालः नीचैः वदति. गजः उच्चैः गर्जति. गजः उच्चैः गर्जति. अजा नीचैः वदति. अजा नीचैः वदति. तो विद्यार्थी मित्रों, आपणे जोयुं के कई रीते सरलताथी આપણે સંસ્કૃત સંભાષણમાં નિપુણતા પ્રાપ્ત કરી શકીએ છીએ. છાત્રાः ध्यानेन पश्यन्तु. अश्वः शीघ्रं धावति. अश्वः शीघ्रं धावति. पिपीलिका मंदं चलति. पिपीलिका मंदं चलति. सिंहः उच्चैः गर्जति. सिंहः उच्चैः गर्जति. अजा नीचैः वदति. अजा नीचैः वदति. विद्यार्थी मित्रों, આપણે સંસ્કૃત સંભાષણની આ શ્રેણીમાં ઘણા બધા સરળ એકમો દ્વારા આપણે ધીમે ધીમે સંસ્કૃતને આપણી વ્યાવહારિક ભાષામાં ઉતારવાના પ્રયત્નો કરી રહ્યા છીએ. તો હજી પણ આપણે એક એવા જ સરસ મજાના અને સરળ એકમ તરફ આગળ વધવાનું છે. તો ચાલો મિત્રો, જવું છે ને? તો ચાલો જઈએ. अपि अस्तु अहम न जानामि. वर्गखंडे कः अस्ति. वर्गखंडे कः अस्ति. चिन्तयतु छात्राः. शोभनं वर्गखंडे
રોહનઃ અસ્તિ મોહનઃ અપી અસ્તિ. ત્વમ કિમ કરોસી? ત્વમ કિમ કરોસી? વદતુ છાત્રાः. ઉત્તરમ દદાતુ. ઉત્તમમ અહમ લિખામિ. અહમ ચિંતયામિ અપી. शीतके किम अस्ति? छात्राः ध्यानेन पश्यन्तु. शीतके किम अस्ति? वदतु छात्राः. उत्तमं शीतके शाकम् अस्ति. शीतके शाकम् अस्ति. फलम् अपि अस्ति. उद्याने किम अस्ति? उद्याने किम अस्ति? ध्यानेन पश्यन्तु छात्राः. उत्तरं ददातु. उत्तमम् उद्याने वटवृक्षः अस्ति. निम्बवृक्षः अपि अस्ति. जलम् आवश्यकं वा? जलम् आवश्यकं वा? अस्तु जलं ददातु. अस्तु जलं ददातु. मिष्टान्नम् आवश्यकं वा? मिष्टान्नम् आवश्यकं वा? छात्राः वदतु मिष्टान्नम् आवश्यकं वा? अस्तु मिष्टान्नं ददातु. अस्तु मिष्टान्नं ददातु. चाकलेहः आवश्यकं वा? छात्राः ध्यानेन चित्रं पश्यन्तु. चाकलेहः आवश्यकं वा? अस्तु ददातु. अस्तु ददातु. किं त्वं जानासि? किं त्वं जानासि? अहं न जानामि. अहं न जानामि. कन्दुकं केन क्षिप्तं? छात्राः चित्रं ध्यानेन पश्यन्तु. कन्दुकं केन क्षिप्तम्? अहं न जानामि. अहं न जानामि. વિદ્યાર્થી મિત્રો, આપણે સંસ્કૃત સંભાષણના આ વર્ગ દ્વારા કોઈ પણ પ્રશ્નના ઉત્તરોને આપણે સરળતાથી આપવાના પ્રયત્નો કર્યા. તો આપણે આવી જ રીતે સંસ્કૃત ભાષાને આપણી વ્યાવહારિક ભાષા બનાવવાના પ્રયત્નો કરીએ. ધન્યવાદ.